श्रीलक्ष्मीनृसिंहा करावलम्बस्तोत्रं श्रीमत्पयोनिधिनिकेतनचक्रपाणे भोगीन्द्रभोगमणिरञ्जिता पुण्यमूर्ते योगी शाश्वतशरण्यभवाब्धिपोतो लक्ष्मीनृसिंहा मम देहि करामलम्बं ब्रह्मेन्द्ररुद्रमरुदर्क किरीटकोटौ सङ्घट्टिताङ्घ्रिकमला कमलामलकान्तिकान्ता लक्ष्मीलसत्कुचसरोरुहराज हंसे लक्ष्मीन्दृसिंह मम देहि करावलम्बं कराळकाल नक्रग्रह ग्रहसन ग्रहसनन्विग्रह विग्रहस्यां संसारसागर विशालकराळकालां नक्रग्रह ग्रह विग्रह विग्रहस्य व्यग्रस्य रागरसनोर्मिनि निपीडितस्यां व्यग्रस्य रागरसनोर्मिनिपीडितस्य लक्ष्मी नृसिंहा मम देहि करावलम्बं संसारघोरगहने चरतो मुरारे मारो मारो मारोग्रभीकर मृग मृगप्रवराधितस्य अर्थस्य मत्सर निदाघनिपीडितस्याम् आर्तस्य मत्सरनिदाघनिपीडितस्य लक्ष्मीन्दृसिंहा मम देहि करावलम्बम् संसारकूपमतिघोरमगाधमूलं सम्प्राप्य दुःखशत सर्पसमाकुलस्य दीनस्य देव कृपया पदमागतस्य लक्ष्मीनृसिंहा मम देहि करावलम्बम् संसारभीकर